श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानान्त्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिस्सीदसादनं श्रीमन्महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाचनेपते धेवां भित्रीपदो श्रीमन्महासरस्वत्यै नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुदेवताभ्यो नमो नमः। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रीगं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविदयोर्भो दद्रुवामे धर्मधर्ममा स्मृते सकलकल्याण भाजनं यत्र जायते पुरुषस्तवतन्नित्यं प्रजामि हिरण्यं हरिं सर्वदा सर्वकार्येषु नास्ति तेषावमङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां दियस्तेषां कुतस्तेषां पराभवा येषां देवरस्याम हृदयस्थो जनार्थनः पदापहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। श्रीमन्लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिन्नगर्भाभ्यां नमः। श्रीपुरन्दराभ्यां नमः। अरुन्धतीविशिष्टाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। अपवित्रः पवित्रो वा सर्वापस्तावङ्कतो भव यस्मरेत् पुण्डरीकाक्षं समाह्याभ्यन्तरस्थिः पुण्डरीकाक्षाय नमः। शुभमस्तु। आगम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा हस्तं प्रक्षाल्य गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। संकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। अधोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। ॐ श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भवतुमिषाचाः एते भूं भारकाः एतेषां विरोधेन ब्रह्म कर्मसमारभे। ॐ भूः प्राणानाजन्य मापोज्योतिर्सौम्प्रदं ब्रह्म भूद्भुवस्वरं समस्तकृतक्षेत्रारकाः परमेश्वरमध्यस्य श्रीपरमेश्वरः प्रीत्यर्थो शुभाभ्यां शुभेश्वने मुहूर्ते श्रीमन्महाविष्णुवराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्विवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्धे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यः प्रदेशे भगवतालये भगवत्सन्निधौ कृष्णागोदावरयोर्मध्यप्रदेशे समस्तब्राह्मणहरिहरगुरुजनसन्निधौ अस्मिन् वर्तमानेन श्री पराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षस्य षष्ट्यां शुभतौ वासरः वासरस्तु शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णे एवं गणविशेषनिष्ठायाम् अस्यां शुभतौ अस्य श्रीमान् श्रीवतः गोत्रोद्भवस्य वशिष्ठगोत्रोद्भवस्य प्रदीप्तुदेवनामधेयस्य कुङ्गलगोत्रोद्भवस्य प्रकाशनामधेयस्य भाग्यलक्ष्मीनामदेवत्याः श्रीवत्सगोत्रोद्भवस्य वेङ्कटसायीनामधेयस्य नव्यानामदेवत्याः पगडिशलगोत्रोद्भवस्य श्रीहरिप्रसादनामधेयस्य भाग्यलक्ष्मीनामदेवत्याः पुङ्गनवगोत्रोद्भवस्य अप्पाजीरावनामधेयस्य श्रीलक्ष्मीनामदेवत्याः मन्दकुलगोत्रोद्भवस्य वरुणकुमारनामधेयस्य तरुणकुमारनामधेयस्य बुधनकुलगोत्रोद्भवस्य राजूनामधेयस्य एतहट्टगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटवर्धप्रियनामदेवत्याः अत्ययसगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्य तिलक्कल्याणीनामधेयस्य रागिपुलगोत्रोद्भवस्य दारवीलतनामदेवत्याः पगुडबालगोत्रोद्भवस्य मुरलीचन्द्रधरनामधेयस्य सुमेधनामदेवत्याः चरणगोत्रोद्भवस्य अरुणराधनामधेयस्य इन्दुपदनामदेवत्याः श्रीरकुलगोत्रोद्भवस्य केशवकृष्णचैतन्यनामधेयस्य गुरुबालगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य सूर्यकुमारनामदेवत्याः कमण्डलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य जानकीनामदेवत्याः यशुष्टगोत्रोद्भवस्य भास्करनामधेयस्य माधवीनामदेवत्याः यज्ञेश्वरगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य कवितनामधेयस्य श्रीवत्सगोत्रोद्भवस्य नागराजनामधेयस्य नीरजनामदेवत्याः कञ्चलगोत्रोद्भवस्य श्रीहर्षनामधेयस्य सुवर्णसगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य गुरुबालगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य पवनकुमारनामधेयस्य विद्यानामदेवत्याः नागुलगोत्रोद्भवस्य फैराजनामधेयस्य वरलक्ष्मनामदेवत्याः नवश्यगोत्रोद्भवस्य
जगदीश्वरराव नामधेयस्य नन्दगोत्रोर्भवस्य अशोक कुमार रेड्डी नामधेयस्य श्रीयुतनामधेयवत्याः पुडुबालगोत्रोर्भवस्य वासुकी नामधेयस्य मुणबल्लगोत्रोर्भवस्य रेश्मा नामधेयवत्याः नवलगोत्रोर्भवस्य वेङ्कट दिल्लीश्वरी नामधेयवत्याः पशुनीलगोत्रोर्भवस्य वेङ्कटनरसिंहराव नामधेयस्य पमुडिपल्लगोत्रोर्भवस्य अनिरुद्ध रेड्डी नामधेयस्य मुबालगोत्रोर्भवस्य चन्द्रलेख नामधेयस्य विष्णालगोत्रोर्भवस्य श्रीनिवास नामधेयस्य कमंडल महर्षि गोत्रोर्भवस्य श्रीनिवास नामधेयस्य प्रभोन्नत गोत्रोर्भवस्य वेंकट रमेश बाबू नामधेयस्य गौतमी नामधेयवत्याः पवनोल गोत्रोर्भवस्य शशिकांत नामधेयस्य कौण्य गोत्रोर्भवस्य नारायण स्वामी नामधेयस्य नागश्रवंती नामधेयवत्याः पवनोल गोत्रोर्भवस्य शशिकांत नामधेयस्य कौण्य गोत्रोर्भवस्य नारायण स्वामी नामधेयस्य नागश्रवंती नामधेयवत्याः अमुदाल गोत्रोर्भवस्य महेश बाबू नामधेयस्य लक्ष्मी राज्यम नामधेयवत्याः इरुट्ल गोत्रोर्भवस्य श्रीनिवास नामधेयस्य शोभाराणी नामधेयवत्याः इरुगंडि गोत्रोर्भवस्य शिवानंदकुमार नामधेयस्य सुजाता नामधेयवत्याः पुष्पलता गोत्रोर्भवस्य शिवा कुमार नामधेयस्य तुलसी उमामहेश्वर नामधेयवत्याः पुण्मल गोत्रोर्भवस्य श्रीनिवास प्रसाद नामधेयस्य पद्मावत नामधेयवत्याः कमंडल महर्षि गोत्रोर्भवस्य श्रीनिवास नामधेयस्य नागराणी नामधेयवत्याः विष्णाल गोत्रोर्भवस्य श्रीनिवास नामधेयस्य गुरुवार गोत्रोर्भवस्य चंद्रलेख नामधेयवत्याः प्रभोन्नत गोत्रोर्भवस्य वेंकट रमेश बाबू नामधेयस्य गौतमी नामधेयवत्याः श्रीवत्स गोत्रोर्भवस्य सुनील कुमार नामधेयस्य सुरंज नामधेयवत्याः मार्कण्डेय गोत्रोर्भवस्य गोपी नामधेयस्य लक्ष्मी नामधेयस्य कमल गोत्रोर्भवस्य कृष्णवीर नामधेयस्य माधुरी साई नामधेयवत्याः तेज नामधेयस्य केलोत्सावान गोत्रोर्भवस्य अंजलि नामधेयस्य चट्नार गोत्रोर्भवस्य प्रवीण साई नामधेयस्य वेंकटेश्वरम नामधेयवत्याः भारद्वाज गोत्रोर्भवस्य सुभाष चंद्र बोस नामधेयस्य मारुति वेंकटरम नामधेयस्य यमुनोल गोत्रोर्भवस्य रम्या नामधेयवत्याः वीरबालब्रह्मर्षि गोत्रोर्भवस्य नगदीश्वर नामधेयस्य चैत्र नामधेयवत्याः चिरुनल गोत्रोर्भवस्य साई किरण नामधेयस्य दिव्यकृष्ण नामधेयवत्याः बिलगल गोत्रोर्भवस्य शेषसाई प्रसन्न नामधेयस्य गोत्रोर्भवस्य शेषसाई प्रसन्न नामधेयस्य जपज्ञ गोत्रोर्भवस्य फणिकुमार नामधेयस्य इंदु नामधेयवत्याः कुंटिकोम गोत्रोर्भवस्य वेंकटसुब्बय्य नामधेयस्य नागसुब्बय्य नामधेयवत्याः अग्नेश्वर गोत्रोर्भवस्य नागदिव्य नामधेयस्य बुलगोल गोत्रोर्भवस्य गोपीचंद्र नामधेयस्य रमादेवी नामधेयवत्याः पटपत्र गोत्रोर्भवस्य रघुबाबु नामधेयस्य शिवकुमार नामधेयवत्याः इर्वाक गोत्रोर्भवस्य श्रीनिवास रेड्डी नामधेयस्य रमादेवी नामधेयवत्याः पशुमनोल गोत्रोर्भवस्य श्रीनिवास नामधेयस्य विनोद नामधेयवत्याः ऋषिषट्ल गोत्रोर्भवस्य गीता राम नामधेयस्य कुरविल गोत्रोर्भवस्य लता नंदिनी नामधेयवत्याः वशिष्ठ गोत्रोर्भवस्य नामधेयस्य नागदेवी नामधेयवत्याः इटवाल गोत्रोर्भवस्य नरसिंह नामधेयस्य जोन्नगल गोत्रोर्भवस्य सुब्बारेड्डी नामधेयस्य अत्रक्ष नामधेयवत्याः कौण्य गोत्रोर्भवस्य करुणाकरेड्डी नामधेयस्य श्रीदेवी नामधेयवत्याः कौण्य गोत्रोर्भवस्य चन्नमल्लु सांबलक्ष्मण नामधेयवत्याः कानंगल गोत्रोर्भवस्य नरसिंहराव नामधेयस्य नंदिनी नामधेयवत्याः शिवराल गोत्रोर्भवस्य यज्ञनारायण नामधेयस्य अरुण नामधेयवत्याः रागा गोत्रोर्भवस्य नेहरू नामधेयस्य सीताराम नामधेयवत्याः जट्ल गोत्रोर्भवस्य शोभनाथ दृढव नामधेयस्य सरोज नामधेयवत्याः शिवत्स गोत्रोर्भवस्य श्रीवत्स गोत्रोर्भवस्य शिवशंकर शर्मा नामधेयस्य दीप्ति नामधेयवत्याः पुष्पमल गोत्रोर्भवस्य वसु नामधेयस्य साम्राज्य लक्ष्मी नामधेयवत्याः कुणाल गोत्रोर्भवस्य नागश्रवंत नामधेयस्य कमंडल ऋषि गोत्रोर्भवस्य अनुदीप नामधेयस्य नागेन्द्र गोत्रोर्भवस्य श्रीराम पवन कुमार नामधेयस्य विजय दुर्ग नामधेयवत्याः पुण्य गोत्रोर्भवस्य वीर वेंकट राममोहन राव नामधेयस्य राज्यलक्ष्मी नामधेयवत्याः मृदनोल गोत्रोर्भवस्य हर्षित नामधेयस्य मृगोल गोत्रोर्भवस्य शुभ वेंकट नागराज नामधेयस्य पालविल गोत्रोर्भवस्य अनूष नामधेयवत्याः पशुरेल गोत्रोर्भवस्य नागलक्ष्मी नामधेयस्य काशबाल गोत्रोर्भवस्य साई कृष्ण श्रीललित नामधेयवत्याः हिमदल गोत्रोर्भवस्य श्रीनिवासराव नामधेयस्य ज्योति नामधेयवत्याः कमंडल ऋषि गोत्रोर्भवस्य अनुदीप नामधेयस्य कमंडल ऋषि गोत्रोर्भवस्य अनुदीप नामधेयस्य यजमानस्य सहकुटुम्बस्य सबान्धवस्य सरक्षकस्य आयुष्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं भक्तिज्ञानवैराग्योग्यताफलसिद्ध्यर्थं वंशाभिवृद्ध्यर्थं गोत्राभिवृद्ध्यर्थं शरीर आरोग्यताफलसिद्ध्यर्थं धनकनकवस्तवाहनपुत्रपौत्राभिवृद्ध्यर्थं श्रीमहासुब्रह्मण्यस्वामिदेवता दिव्यानुग्रहकटाक्षयोग्यताफलसिद्ध्यर्थं यजमानस्य हस्तेन सर्परूपी सुब्रह्मण्यस्वामिदेवता प्रतिष्ठाप्रतिमारूपेण ध्यानावाहनादि षोडशोपचारधीरपूजाञ्च करिष्यामः అశ్మశ్రీగురుభ్యో నమో నమః. భగవద్బంధువులారా, శ్రీ వైదిక ధర్మపీఠం యొక్క ఆధ్వర్యంలో అనేక మంది భక్తులు అనేక కామ్యార్థమై అనేక నాగప్రతిష్టాపన కార్యక్రమాలు నిర్వహించి ఆచరించి ఉన్నారు. భక్తుల యొక్క కోరిక మేర ప్రతిష్టాపన విగ్రహాలన్నిటికీ కూడా ప్రతి మంగళవారం విశేషంగా పూజాది కార్యక్రమాలు జరుగుతూ ఉన్నాయి. రుసుము చెల్లించిన వారు ఎవరైనా సరే గోత్రనామాలు రాని పక్షాన, అదేవిధంగా గోత్రనామాలు తప్పున్నట్లయితే మాత్రం మాకు తెలియచేయండి. ఈరోజు పురస్కరించుకొని మనకి 4వ తారీఖు మంగళవారం ఆగస్టు ఈరోజు ప్రతిష్టాపన విగ్రహాలన్నిటికీ కూడా
పూజాది కార్యక్రమాలు జరుగుతున్నాయి. అందరూ ఈ యొక్క వీడియో కంటిన్యూషన్లో ఆ యొక్క విగ్రహాలకు పూజాది కార్యక్రమాలు నిర్వహించే యొక్క వీడియో కూడా కంటిన్యూషన్లో ఉంటుంది. అందరూ చూసి ధరించవలసిందిగా కోరుచు. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. హరి ఓం తత్సత్.